तो एतावता चतुश्चत्वारिंशत् पर्यन्तम् तत्र पशुभूमिकायां पशुभूमिकायां सर्वकर्तृत्वादि शक्त्यात्मक चिद्गगनचरित्वेन पशुभूमिकायां भगवत्याः तत्र निरूपणं विधाय इदानीं पतिभूमिकायां सर्वकर्तृत्वादि शक्त्यात्मक चिद्गगनचरित्वेन प्रथमः चिद्गगनचरित्वेन खेचरी चिद्गगनचरित्वेन खेचरी अभेद निश्चयादि आत्मना अभेद निश्चयः भवति गोचरी अभेद आलोचनादि आत्मा भवति दिक्चरी स्वांगकल्पनाद्वय प्रथा प्रसार प्रमेयात्मा भवति भूचरी। तो एवं पतिहृदय विकासिना स्फुरदपि खेचरी आदि शक्ति चतुष्टयं सांशं शिवतत्वाद बहिर्भूतं च पतिहृदय विकासिता स्फुरदपि पतिहृदय विकासः भवति स्वांगकल्पना द्वय प्रथा सार प्रमेयात्मना और अभेदालोचनेन अभेद निश्चयेन सर्वज्ञ सर्वकर्तादि शक्त्यात्मकत्व चिद्गगनचरित्वात् तद्भवति पतिहृदय तस्य पतिहृदय विकासिना यस्य पत्युः हृदयं विकसति येन तद्रूपेण स्फुरदपि खेचरी आदि शक्ति चतुष्टयं सांशं शिवतत्वाद् बहिर्भूतं च त्रिपुरास्यागत शिवतत्वात् निस्तरंगात् शिवात् तत्र चिदाम्बुधेः सीकराणि खलु अन्यानि खेचरी इत्यादि यद्वा पश्यन्त्यादि वाचां विवर्तः सीकराणि सन्ति किन्तु तत्तु न यत्तु द्वैताद्वैत विभाग शून्यम एतावता यावद्वैत विभागः अद्वैत विभागः बहिर्मुख इदन्ता तत्र प्रसरः अहन्तायाः अतिरेकः इदन्तायाः अतिरेकः तावत् भवति शिवतत्वात् बहिर्भावः। यदानीं शिवतत्वात् द्वैत अद्वैत विभागः नावशिष्यते शिवतत्व सामरस्यापन्नं चिति रूपं सर्वं चिति अत्र स्वातंत्र्य शक्ति पुरायत खेचरी सर्वत्र सर्वकर्त्वादि शक्त्यात्मक आदि इति पदेन सर्वकर्तृत्व सर्वज्ञातृत्व और इच्छा शक्ति स्वातंत्र्य शक्ति एतान आहत्य सर्वापि शक्तयः स्वातंत्र्य शक्त्याम् अंतर्भाव्यन्ते अंत स्वातंत्र्य शक्ति पुनः परमेश्वरेण सामरस्यापन्ना सति सामरस्यापन्ना सति अबहिर्मुखाः अबहिर्भूतं शिवतत्वात् अबहिर्भूतं च। तो यदानीं शिवतत्वात् बहिर्भूतं तदानीं वाग्व्यापारः परादि दशासु प्रसरः यदानीम् अबहिर्भूतः तदानीं भवति वाग्व्यवहार गोचरीभूतम् इति न वाग्व्यापार वाग्व्यवहार गोचरीभूतम्। स्पष्टं नीरज भरद्वाज जी। यदानीं शिवतत्वात् बहिर्भूतं तदानीं वागादि प्रसरः वागादिभ्यः निरूप्यत्वं भवति। यदानीं द्वैताद्वैत विभागवर्ज्या स्वस्मिन् अर्थात शिवतत्वात् अबहिर्भूता शिवे एव सर्वं समाविष्टं तदानीं कथं बटधान्यकणिकायाम् इव तत्र बटवृक्षः बटधान्यकणिकायां समाविष्टः एवमेव सम्पूर्णं विश्वजातं बटधान्यकणिकावत् कस्मिन् परायाम् और सा च परा परमेश्वरेण सामरस्यापन्ना भवति तदानीं किं भवति वाग्व्यवहार गोचरत्वं न भवति न वाग्व्यवहार गोचरीभूतम् इति इमम् आगम संप्रदाय सिद्धम् अर्थं मातुः परापर विग्रहोपन्यासमुखेन प्रबोधयन्। परविग्रह किं बहिर्भूतम्
वाचाम विषयः अपर विषय पर विषयः वाचाम अगोचरत्वम और शिवे शिवतत्वाद अबहिर्भूतम शिवाद बहिर्भूतम वागादि व्यवहार गोचरः अपर विग्रह। तो उभयोः उभयोरुपन्यास मुखेन प्रबोधयन् मातरं नुत्वा अभिमुखीकरोति। अग्रे वक्ष्यति अस्य स्तवनस्य तत्र भवति दृष्टफलं तु भगवत्या स्तवनं दृष्टफलं भगवत्या स्तवनं स्तुतिजन्यं भगवत्याः प्रसादनम् अदृष्टफलम् आगमशास्त्रस्य गूढ़े अभिप्राये प्रवेशः निगूढ़े अभिप्राये प्रवेशः पठ्यतां खेचरे प्रवृत्तियच्चतुष्टयम् सांशमं तव तद बहिर्वपुः। भट्ट जी भवतां ध्वनि न श्रूयते। सांशमं तव तत् बहिर्वपुः यद्वयाद्वय विभाग घस्मरम्। ये भवता पठ्यते जी नीरज जी शिवम मणि शिवम मणि चिदगन चंद्रिका वर्तते। जी जी स्वामिचरणः। पंचचत्वारिंशत्तमः श्लोकः पठ्यते खेचरी प्रभृति यच्चतुष्टयम् खेचरी प्रभृति चतुष्टयम् सांसमं तव तद्बहिर्वपुः साम समम्ब तव तद्बहिर्वपुः यद्वयाद्वय विभाग घस्मरम् यद्वयाद्वय विभाग घष्मरम् तन्निरंशम बहिर्णवाक्पदम् तन्निरंसम बहिर्नवाक्पदम्। तस्य पदसंगतिः एवं भविष्यति। हे अम्ब तव यद् बहिर्वपुः खेचरी प्रभृति यच्चतुष्टयम् सांशम् तत्र खेचरी इत्यादिषु किं भवति व्याप्तिः चिद्गगने व्याप्तिः अभेदनिश्चयः अभेदलोच आलोचनं स्वाङ्गकल्पना प्रधार प्रसरः। तो ईदृशं यत् चतुर्विधं यत् तव शरीरं सांशम् अर्थात् अंशांशि भावोपेतं यत् तव शरीरं तव तद् बहिर्वपुः बहिर्मुख प्रसरोन्मुखः सुशिक्षोन्मेष सुशिक्षोन्मेषेण प्रधाम संप्राप्तं तव शरीरं वर्तते। किन्तु अंतर्मुखतया शिवेन अविनाभावभूता यदानीं भवति सामरस्यापन्ना तिष्ठति तादृशं तदानीं भवत्याः शरीरं कीदृशं द्वयाद्वयविभागघस्मरं यद्वयाद्वयविभागः त्रिपाठी जी श्रूयताम् सद्वितीयत्वव्यपेक्षया भवति अद्वितीयत्वम् अद्वितीयत्वं द्वितीयस्य द्वैतस्य द्वैतं भवति अद्वैतस्य प्रतियोगी। तो सति अद्वैते द्वैतः सति द्वैते अद्वैतः उभयोः द्वैताद्वैतयोः अन्योन्य प्रतियोग्य प्रतियोगित्व भावः वर्तते। तो तत्र द्वैत अद्वैतेन द्वैत भावः निरस्यते द्वैत भावः द्वैते निरस्यते। किंतु अद्वैतः अद्वैत भावः सद्वितीयत्वविपेक्षया भवति वस्तुतस्तु द्वैताद्वैत विभागः अपि न विद्यते। तद्योतनाय द्वयाद्वय विभाग घस्मरं भगवत्या ब्रह्म विद्यात्मिकाया भगवत्याः द्वैतस्य अद्वैतस्य च यो विभागः अर्थात द्वैताभ्यां परतरं यत् भगवत्याः रूपं वर्तते उभय युगपत् एव उभयोः कवलीकारः भगवत्या यत् क्रियते घस्मरं तत्र घस्मरं नाम ये ताच्छील्येपि घस्मरं भवति किम् अत्तुं शीलमस्येति अदनिष्ट घस्मरं यत् घस्मरं वपुः ततो उभयोः द्वयाद्वयविभागम् आत्मसात् कर्तुं यत् भगवत्याः शरीरं यद्वा विभागं कबलीकृत्य भगवत्या यत् स्वसंवेद्याकारं स्वप्रकाशात्म वपुः शरीरम् अवशिष्यते
तत् निरंशः निरंशम अबहिर अबहि अर्थात अंतर्भूतम अंतर्मुखतया अवस्थिति तत्र बहिर्भाव न भवति बहिर्भाव भवति द्वैत भिन्न द्वैत्य प्रथात्मकत्वम भिन्न द्वैत्य प्रथात्मकत्वम अद्वय तत्र कर्मणे मले भवति किम शुभाशुभ वासना मयत्वम शुभः किम शुभम किम अंतर्मुखतया अवस्थिति अशुभम बहिर्मुखतया प्रसरः शिक्षोन्मेषः तो उभयोर अतीतम भगवत्या यत् शरीरम उभयोः खस्मरम उभयोः आत्मसात् कर्तुं यत् भगवत्याः शरीरम आसाद्यते तत्शरीरम वाक्पदम नहीं वचोभिः न निरूप्यते तर्हि एव उपनिषत्सु वेदेऽपि उक्तं क्वचिदस्याः परमं जगाम न कोऽपि इत्यर्थः पदमिदं निगतव्याख्यातम् अर्थात् तस्य नास्ति बहु अस्मिन् किमपि निगूढं नास्ति अर्थात् अस्य अर्थावगति सुकरतया भवति अथ साम्प्रतं चिद्रूपं शिवतत्त्वम् अकुलं ततो निर्गता चिद्रूपा पञ्चवृत्तितनोः शक्तिरखिलं कुलं विश्वं प्रभासयति वृत्तयश्च पञ्चप्रमाण विपर्यय विकल्प निद्रास्मृतिरूपाः योगसूत्रोक्तलक्षणस्वरूप अग्रे वक्ष्यमाण पञ्चवृत्तीनां पञ्चमहाभूतेभ्यो तत्तद्गुणान् गुणरूपत्वम् आगमरहस्यं वर्तते यद्यपि वृत्तीनां तत्र मतान्तरे अस्मदादिषु तु वृत्तयः अत्र भवन्ति चित्तवृत्तयः तत्र चित्तस्य चित्तं स्वयम् अपञ्चीकृत पञ्चमहाभूतेन चित्तादीनां भवति सूक्ष्मरूपं किन्तु अत्र योगप्रक्रियायां योगसूत्रे भगवत्याः चित्शक्त्याः एव पञ्च प्रमाणविपर्यय विकल्पनिद्रा स्मृत्यात्मिका पञ्चवृत्तयः योगसूत्रोक्तलक्षणं योगसूत्रे लक्षणं किम् किं जी शिवम मणि जी भवतः योगसूत्राणि अपि अधीतानि किम् तत्र प्रमाणिनाधीतानि पाञ्चन प्रमाणं भवति तदिविधः प्रत्यक्षानुमान आगमः जी विपर्ययः भवति शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः मिथ्याज्ञानमतद्रूपप्रतिष्ठः विपर्ययः नूनं जी अभावप्रत्यालम्बनवृत्तिर्भवति निद्रा अनुभूतविषया सम्प्रमोषः भवति स्मृतिः तो एवं योगसूत्रोक्तलक्षणस्वरूपा योगसूत्रेषु पातञ्जलेन ऋषिणा आसां वृत्तीनां यादृशानि लक्षणानि प्रोक्तानि तद्वत्यः तत्तदलक्षणस्वरूपिण्यः पञ्चवृत्तयः श्रवणम् जी योगसूत्रोक्तलक्षणस्वरूपा पञ्चवृत्ति कुलप्रभासनमेव तस्याः शक्तेः श्रमः अत्र श्रमा मन्ये व्यापार इत्यादि विवीक्षया एषि श्रमः व्यापारः कुलप्रभासनमेव च तस्याः शक्तेः श्रमः सा शक्तिः तस्याः शक्तेः कुलस्य अत्र कुलं नाम षट्त्रिंशत् तत्त्वात्मकं प्रपञ्चं यद्वा कुलं नाम विश्वप्रपञ्चं वा तस्य अकुलम् अकुलः शिवः सम्पूर्णं कुलं प्रकाशयति तद् अर्थात् तस्मिन् चित्ताम् आदधाति चित्तायाः आधानम् एव अस्याः शक्तेः व्यापारः समाधौ निद्रायां वा निरोधरूपेण और यत्नेन स्वतो वा विश्रमाय शिवतत्त्वाभिमुखो अकुलेन शिवेन संगता यदानीं कुलप्रभासनं बहिर्मुखतया प्रसरः तदानीं कुलं प्रकाशयति तर्हि एव प्रकाशितः तत्र तर्हि गुडपिण्डस्य मधुरतां न मुञ्चति शिवतत्त्वस्य पृथ्वीपर्यन्तं तत् शक्त्या प्रकाश्यते शिवस्य पृथ्वी पृथ्वी पर्यन्तान् तत्त्वानां रूपाणि विभर्ति एक एव शिवः षट्त्रिंशत् तत्त्वात्मना स्फुरति कुलप्रभासनरूपव्यापारात् विनिवृत्ता शिवे एव पुनर्विश्रमम् उपैति इति इमम् आगमवादं मात्रस्वरूपोपन्यासमुखेन मात्रस्तुतिपरितया उपन्यस्यति कुलप्रभासन रूप व्यापार कुलप्रभासम बहिर्मुख सचक्षोन्मेष यद्वा अपरदशायां शक्ति कुलम प्रकाशयति और परा दशायां शिवेन सामरस्यापन्नाः यदानीं भवति अंतर्मुखतया यदानीं शिव अबहिर्भूता तिष्ठति तदानीं सा शिवे
विश्रमम् उपैति शिवेन सामरस्यापन्ना भूत्वा तिष्ठति इति कुलप्रभासनरूपव्यापाराद् विनिवृत्ता कुलस्य तदानीं वटधान्यकणिकान्यायेन कस्मिन् बटधान्यकणिकायाम् एक बटवृक्षवत् सम्पूर्णं कुलम् एकस्मिन् वृक्षे पटे निहितं भवति अदैव तत्र प्रकाशप्रकाशकभावाभावात् प्रकाशप्रकाशकभावः तत्र न भवति अत एव भगवती पुनर्विश्रमम् उपैति स्वयं स्वसंविदाकारतया स्वप्रकाशात्मना शिवेन सामरस्यापन्ना तिष्ठति अर्थात शिव अबहिर्भूता भवति एव एनम् आगम शास्त्र सिद्धान्तं पुरस्कृत्य महाकविः भगवतीं स्तौति पंचवृत्ति तनुरंब निर्गता पंचवृत्ति तनुरंब निर्गता शक्तिरर्पित कुल प्रभासना शक्तिरर्पित कुल प्रभाषणा त्वं शिवादकुलतः समेयुषि त्वं शिवादकुलतः शमेयुषि तेन तत्र पुनरेषि विश्रमम् तेन तत्र पुनरेषि विश्रमम् एयंब अकुलतो विश्वप्रपंचरहितात् शिवात् कुलं शक्तिरित्याहु अकुलम् अकुलः अकुलं शिव उच्यते कुलोत्तीर्णः शिवः कुलावच्छिन्ना शक्ति कुल कुल अर्थात कुल रूपेण शक्तिरेव स्वात्मानं शक्तिरेव कुलम् अकुलतो विश्वप्रपंचराहित्यात् शिवात् निर्गता पंचवृत्तितनुः पतञ्जलेषु किमुक्तं तदा दृष्टस्वरूपेव स्थानं स्वरूपावस्थितः दृष्टा भवति शिवेन तदानीं चिति शक्तिः शिवेन अविनाभावापन्ना तिष्ठति बहिर्मुखप्रसरदशायां सा एव शिवात् बहिर्निर्गताः किं भवति निर्गता पंचवृत्त्यात्मिका भवति वृत्तिसारूप्यमितरत्र निद्रादौ तु कुलप्रभासानुव्यापारात् शक्तिस्त्वम् अर्पितकुलप्रभासना अर्पितं शिवाय दृष्टे समर्पितं दृष्टा दृष्टरे समर्पितं ये दृष्टरे इति साधुप्रयोगः न प्रतीयते रामचंद्र महाभागा दृष्टरि इति दृष्टुः दृष्टि दृष्टरि यस्य अधिकरणे दृष्टा इत्यस्य किं रूपं भवति द्रष्टरि एव आचार्य अत्र दृष्टरे इति लिखितम् अन्ये कश्चित् अस्मिन् भव्यः मुद्रणस्खलत्यश्च अत्यधिकाः सन्ति भवितुमर्हन्ति आचार्य अर्पितं शिवाय अच्छा च दृष्टरे दृष्टरे चतुर्थी वर्तते तत्र अर्पितं समर्पितम् इति व्यपेक्षया दृष्टरे शिवाय अर्पितम् अर्पितकुलप्रभासना त्वम् एव भवति अर्पितकुलप्रभासना अर्पितं शिवाय दृष्टरे समर्पितं कुलस्य प्रभासनं यया सा तथोक्ता भवति शिवाद निर्गता अर्थात शिवात निर्गता आगम सिद्धांते तु शिवात निर्गता दृष्टस्वरूपे अवस्थानं चित्तवृत्ति निरोधेन दृष्टुः स्वप्रकाशात्मनि शिवे यत् अवस्थानं भवति तत्र सकृतपि अवस्था अवस्थितः सन् बहिर्मुखदशायां पुनः यदि ततः व्युत्थानं भवति वृत्तिसारूप्यं भवति तेन तस्य दृष्टृत्वं दृष्टृत्वं न बाध्यते ये आगम सिद्धान्ते वर्तते तत् कथं वर्तते यतो हि उन्मनीदशायां समन्यां तु पाशजालसहस्रैः परिवृतः ये प्रमाता पाशजालादेवी परिवृताः पशुपदं प्राप्यते किन्तु सकृदपि प्रमातरी उन्मनीपदे स्थितः ततः अवरूढः पुनः स तु समनीदशामापन्नः व्याप्तिदशाम् आपन्नः शक्तिदशाम् आपन्नः सन्नपि पाशैः पुनः न निबध्यते अर्थात तत्र सकृदपि यदि तस्य स्वरूपावस्थितिः भवति तदनन्तरं तस्य पुनः ततः व्युत्थानं न भवति किन्तु तस्य केवलं तस्य अर्पितकुलप्रभासना अर्पितं शिवाय दृष्टे समर्पितं कुलस्य प्रभासनं यया सा तथोक्ता भवति
बहिर्मुखदशायां निद्रायां समाध्यादिदशायां कुलप्रभासन व्यापारात् विनिवृत्ता तत्र अनुभूत न किम् अभावप्रत्यालम्बनवृत्तिः भवति निद्रा तो तस्य समेषां वृत्तीनां विषयाणाम् अभावः और केवलम् एक निद्रा तत्र अभाव अनुभूत न अभाव प्रत्यालम्बनस्य अभाव प्रत्यालम्बनाकाराय वृत्तिर्भवति तस्मिन् अवस्थिता अपि भगवती कुलप्रभासन व्यापारात् विनिवृत्ता तत्र कुलं सम्पूर्णं कलं कुलं तत्र बीजरूपेण अवतिष्ठति तस्य प्रकाशन प्रकाश्य प्रकाशक व्यापारः भेदः तत्र नावशिष्यते अतएव कुल निद्रादौ अपि आदि इति पदेन समाधि तो निद्रा इति पदेपि कुलप्रभासन व्यापारः न भवति अतएव ततः विनिवृत्ता और समाध्य दशायाम् अपि कुलप्रभासन व्यापार तव कुलोत्तीर्णत्वात् समाधि दशायाम् अपि शिवात्मैक्य प्रत्यभिज्ञा दशायामपि भगवती कुल प्रभासन व्यापार विनिवृत्ता भवति तेन शिवेन समयुषी संगता सती समयुषी सामरस्यं भावं प्राप्तुम् इच्छा समयुषा समयुषी भूत्वा तेन तत्र पुनः विश्रमम् एषी प्राप्नोषि शोभनम् जी अथ इदानीं प्रमाणादिवृत्तिपञ्चकं जडं भूतजातं प्रकाशयति तस्यैव गुणभूतं चित्तवृत्तिनिरोधरूपेण योगेन लक्ष्यते अग्रिमे सप्तचत्वारिंशत्तमे स्तोत्रे भूतगुणवृत्तिरूपेण पञ्चवृत्तीनां समन्वयः क्रियते आगमशास्त्रे गुरोः वचनम् एव तावत् प्रधानं भवति आगमशास्त्रवचनं प्रमाणं भवति तत्र युक्तिः अत्र न भवति यदि एवं पृच्छेत् चेत् मातृकाचक्रविवेके चतुर्दशारम् आरभ्य श्रीचक्रार्चनं कथं क्रियते तद् जिज्ञासितुं न शक्यते तत् गुरुक्रमम् आश्रित्य एव यद्भवति तत् साफल्यम् इति एवम् इहापि प्रमाणादिवृत्तिपञ्चकस्य जडभूत जातस्य प्रकाशकत्वं तत्र वृत्तीनां जडभूत सदा ज्ञाता चित्तवृत्तीनां प्रकाशकत्वं यद्यपि तत्र पातञ्जलानां मते सुसंगतं न प्रतीयते यद् इहापि आगमशास्त्रे अन्यत्र अस्य एवं न लिखितं न क्वापि एवम् अस्य प्रमाणं तथापि अत्र यतो हि महाकविना यद्वा युक्तितो अम्बा युक्तितः युक्ति निरोधरूपेण युक्तितः निरोधरूपयोगेन वृत्तिभ्यः वृत्तिज्ञाने वृत्तयः एव पञ्चभूतात्म रूपेण बहिः प्रसरन्ति अर्थात् तत्र किं वदति आकाशात्मिका वृत्तिर्भवति किम् आकाशात्मिका वृत्तिः भविष्यति स्मृत्यात्मिका स्मृतिवृत्तिः वायुः भविष्यति वायुः भवति निद्रा अभावप्रत्ययालम्बनवृत्त्यः वायुः भविष्यति तत्र विकल्पः भविष्यति विकल्पः भवति वह्न्यात्मिका विपर्ययः भवति जलात्मिका और पृथिवी प्रमाणं भवति पृथिव्यात्मिका तत्र काठिन्यादिगुणेभ्यः अस्य वृत्तिः अस्य बहुविस्तरः मातृकाचक्रविवेकेऽपि वर्तते तत्र किन्तु तत्रत्या युक्तिः अत्र न लगति अत्र न स्वीक्रियते अच्छा आप पट्टेदाम जी पंडित जी ये स्वरूप हाँ युक्ति तो किंचित अस्य अवशिष्टं पूर्वस्तु श्लोकस्य श्लोकसम्बन्धः अत्र किंचित अवशिष्टम् यदा तु तदेव वृत्तिपञ्चकं सिद्धिसम्पन्नं धर्मिणं सविकल्पं जीवं गोचरयति तदा सिद्धनामकं सम्पद्यते सिद्धधर्मः अथ इदानीं प्रमाणादिवृत्तिपञ्चकम् अस्माकं मते तु शिवं मणिजी भवता अत्र हठयो प्रदीपिकाधीता न वा अस्माकं मण्डल्याम्
जी किंचित अधिकं संचरणं। तत्र हठयोगप्रदीपिकायाः टीकाकारः लिखति हठयोगः भवति हठयोगः राजयोगे समर्पकः। अस्माकं मते तु राजयोगः आगमे पर्यवसीयते। गुरुक्रमागमात् यस्य सूत्रस्य यादृशो अर्थः तं गूढार्थं गुरोः गुरुपरम्परातः गुरोः सकाशात् अधिगतम् उपायम् आश्रित्य तत्र भवति आगमेषु भवति राजयोगस्य पर्यवसानं। कथं रामचन्द्र महाभाग? सत्यमाचार्य एवमेव अस्ति पारमार्थिकं तत्त्वम् अत्रैव भवता निरूप्यते आचार्य। महर्षिणा तु केवलं सूत्रितमेव व्यासेन भगवता तस्योपरि व्याख्या लिखितं तत् केवलं तत्र बुद्धिव्यापारमात्र। शाब्दबोधमेव भवति तत्र अनुभूतिस्तु तत्र साक्षात् न भवति अत्र यन् निरूप्यते तेन तत्र किञ्चित् किञ्चित् प्रतीयते रहस्यात्मकं तत्। तदा वृत्तयः पञ्चभूतजातं प्रकाशयति वृत्तिपञ्चकं तस्यैव गुणभूतं चित्तवृत्तिनिरोधरूपेण योगेन लक्ष्यते। अत्र निरोधः नाम अन्यथा तत्र योगशास्त्रेषु मोक्षशास्त्रेषु क्षिप्त विक्षिप्त मूढ निरुद्ध एकाग्र इति भवन्ति चित्तस्य वृत्तयः चित्तस्य भूमिकाः। क्षिप्त विक्षिप्त मूढ़ निरुद्ध एकाग्र इति पंचसु भूमिकासु अन्यान् व्यावृत्य क्षिप्त विक्षिप्त मूढ़ निरुद्ध भूमिकान् व्यावृत्य एकाग्र भूमिकायाः अभ्यासेन तद्भवति चित्तवृत्तीनां निरोधरूपः। तो अत्रापि चित्तवृत्तिनिरोधः तत्र मनो व्यापाररूप एव संकल्पः किं किं नामस्य तत्र संकल्पेनैव भवति वृत्तीनां निरोधः। तो अत्र योगः किं चित्तवृत्ति योगश्चित्तवृत्ति निरोधः पंचभूतजातं प्रमाणादिवृत्तिपञ्चकं जडपञ्चभूतजातं यदानीं प्रकाशयति तस्यैव गुणभूतं तस्य भूतपञ्चकस्य गुणभूतं भूतपञ्चकस्य गुणभूतं किं शब्दस्पर्शरूपरसगन्धाः तत्र पृथिव्यादितारतम्येन पुनः आगतः आगमसिद्धान्तपञ्चदशी तत्र कामकलाविलासरीत्या पृथिव्यप्तेजो वायु आकाश एकं पञ्चचतुर्त्री द्विः एक इति क्रमेण आहत्य पञ्चदशगुणानां तत्र व्यापार पञ्चदशगुणानां पुनः आकारादि षोडश आहत्य षोडश सप्तदशी कला विसर्गात्मिका तान् आहत्य षोडश कलाः चन्द्रमसः चित्सूर्यस्य चिद्गगनस्तर्येवस्य निगूढ़ो अर्थः चिद्गगनचन्द्रिका चिद्गगने चित्चन्द्रस्य छटा आभा चन्द्रिका ज्योत्स्ना इति ग्रन्थस्य अभिधानम् इदानीं सुस्पष्टं भवति। तस्यैव गुणभूतं चित्तवृत्तिनिरोधरूपेण योगेन लक्ष्यते। तथा हि यदा वृत्तयः समुदाचरन्ति तदा सकार्याणि पञ्चभूतानि कुलाख्यानि अवभासन्ते। तो चित्तवृत्ति निरोधः नाम भूत पंचकस्य गुणभूतं चित्तवृत्ति निरोध रूपेण योगेन लक्ष्यते। तो वृत्ति सारूप्यं प्राप्तः और वृत्ति सारूप्यं तदितरत्र इत्यापि तर्हि योगिनां आगमशास्त्रे चित्तवृत्ति निरोधाधीना कार्यसिद्धिर्न भवति। चित्तवृत्ति निरोध रूप व्यापारेण तत्र कार्यसिद्धिर्न भवति आगमशास्त्रे। यत्र यत्र मनो याति तत्र तत्र समाधयः चलित्वा यास्यति कुत्र सर्वं शिवमयं जगत्। निरुद्धापि चित्तवृत्ति वृत्तयः तत्र शिव अवहिर्भूता अनिरुद्धापि बहिर्मुखप्रसरदशायां पंचभूतात्मकत्वेन यद्वा पंचभूतानां गुणत्वेन वृत्तीनां यः प्रसरः तच्च भवति किं शिव अबहिर्भूतम् अर्थात शिवस्य अंतर्भूतं न निरोधोस्तस्य अनावृतरूपत्वात् न निरोधोस्ति
कर्हि चित्तवृत्तीनां चित्तवृत्तिसारोज्यं प्राप्तस्यापि अत्र वृत्तिसारूप्यं वृत्तिसारूप्यं तदितरत्र इत्यत्र पंचभूतानां गुणात्मकत्वेन प्रपञ्चतादात्म्यं प्राप्तः भवति यदानीं चित्शक्तिः तदानीं तदा सर्वकार्याणि पंचभूतानि कुलाख्यानि अवभासन्ते। तदानीम् उपनिषत्सु अन्तर्यामिरूपेण प्रविष्टा या पृथिव्यामन्तरे सञ्चरन् या पृथिवीं वेद यं पृथिवी न वेद इत्यादि रूपेण अन्तर्यामिरूपेण तदैक्षत तो तदैक्षत ईक्षत्याधिकरणे अपाम् आप्ता आप ईक्षत इत्यादि मन्त्राणां अवसरे भाष्यादिषु अस्य महद्विस्तरः वर्तते। यदा वृत्तयः समुदाचरन्ति तदा सकार्याणि पंचभूतानि कुलाख्यानि अवभासन्ते। वृत्तिभिः पंचमहाभूतानां कार्याणां भूतस्य भौतिकस्य च प्रपञ्चस्य अवभासकत्वं वृत्तीनां भवति। कथं? यतो हि वृत्तय एव आसां प्रकाशिकाः। वृत्तिनिरोधे तु अकुलं शिवतत्त्वं चिद्रूपं स्वप्रकाशं प्रकाशत इति कुलस्यैव गुणभूतं वृत्तिपञ्चकं जडस्य। स्पष्टं भवति न वा शिवं मणिजी? जी स्वामी चरण। न तु अकुलस्य शिवस्य वृत्तिपञ्चकं जडस्य तत्र अकुलस्य शिवस्य अर्थात् तत्र शिवस्य अविनाभावदशायां सामरस्वप्रकाशात्मन स्वसंवेद्याकारतया अवस्थितस्य शिवस्य वृत्तीनाम् अविषयत्वम् एव तावत् भवति। तर्हि एव तु एकः अत्र वर्तते प्रमाणस्य तत्र गतिः नास्ति। प्रत्यक्षस्य अनुमानस्य आगमस्य अत्र आगमः नाम भवति शास्त्रप्रामाण्यम् आप्तवचनं वा आप्तवचनम् अपि चित्शक्तीत्यादिपातेन मलानाम् अपाकरणेन शिशवे स्वात्माभेदेन अभ्युपगमयति। न तु इदन्ताकारस्त्वेन उपलक्ष्य। इदन्ताकारास्पदः शिवः वस्तुतः शिव एव न भवति। तत्तु केवलं मनोवृत्तिमात्रं भवति। ध्यायेत् नित्यं महेशं ध्येयकारतामापन्नः शिवः शिव न भवति। तत्र अन्यत्र गुणादिभिः सगुणादिभिः गुणादिभिः उपलक्षितः पृथिवी पंचवक्त्रं त्रिनेत्रं। पंचवक्त्रं नाम पृथिव्यप्तेजवायु आकाशात्मकं पंचवक्त्रं। तत्पुरुष ईशानवामदेव सद्योजात अघोरात्मकं पंचवक्त्रं। त्रिनेत्रं पंचवक्त्राणां त्रिगुणितं कृत्वा एकैकस्य गुणस्य त्रिद्विः एक इति कृत्वा भवन्ति पंचदश कलात्मकत्वं रूपं यद्वा पंचदश गुणात्मकं रूपं। तो तत्र ध्येयाकारतया अविच्छिन्न प्रवाह तैल प्रवाहवत् चित्तवृत्तीनाम् अर्पणं तत् केवलं योगाभ्यास तत् केवलं निर्वाहमात्रं भवति। वस्तुतस्तु अकुलस्य शिवस्य वृत्तयः प्रकाशिका न भवन्ति। तत्तु स्वप्रकाश चिद्रूपत्वेन वृत्त्यनपेक्षणात्। घटेन किं भाति सहस्रदीधिति। वृत्तिनिरोधादि उपायैः शिवः न प्रकाश्यते। उपायजालं न शिवं प्रकाशयेत् घटेन किं भाति सहस्रदीधिति। घटेन जडेन स्वपराभिज्ञेन जडेन स्वप्रकाशात्मा सूर्यः किं प्रकाशयितुं शक्यते? नहीं। घटेन किं भाति सहस्रदि उपायजालं न शिवं प्रकाशयेत् स्वतः प्रकाशः स्वप्रकाशात्मा शिवः उपायादिभिः न प्रकाश्यते। वृत्तिरोधादिभिः उपायैः न प्रकाश्यते। स्वप्रकाशचिद् रूपेण वृत्त्यनपेक्षणात्। तत्र वृत्तिं विनापि अतैव आगमिकानां मते वृत्तिनिरोधजन्येन रूपेण अपि शिवः न प्रकाश्यते। वृत्त्याकारताम् आपन्नः तत्र वृत्तिसारूप्यं प्राप्तः अपि शिवः तत्र न भवति, अपरः भवति। अतएव शिवस्य देशिकवर्यस्य यावान् प्रसरः कलिलावस्थायां देशिकवर्यस्य यावान् प्रसरः भवति, विश्वोन्मेषदशायां देशिकवर्यस्य यावान् प्रसरः भवति, कलिलावस्थायामपि तावान् एव भवति। कलिलावस्थां
विश्व तत्र संपूर्णं विश्वप्रपञ्चं किं कारणीभूतं कारणावस्थायां कलिलावस्थायां यदानीं भवति तदानीमपि तत्र देशिकवर्यस्य दृशेः कश्चित् विकासविशेषः न भवति। इदानीं विश्वेन तत्र विश्वप्रसरदशायाम् अतीव प्रसरानुप्रसरपरम्परायाः विश्वस्य विश्वप्रपञ्चस्य प्रसरः भवति तदानीमेव सङ्कोचः न भवति। तद् इदन्ता वेद्यप्रथायाः अतिरिक्तवेद्यप्रथादशायाम् उपदेशिकवर्यस्य दृशेः किं सङ्कोचः न भवति तर्हि एव सदाशिवदशायां भवति नित्यमलुप्तदृक्शक्तिधावता प्रपञ्चे सति असति कारणावस्थायाम् अवस्थिते सति अपि विश्वं तत्र दृष्टुः दृशेर्विपरिलोपः न भवति। दृष्टासुरदृष्टुः स्वरूपे अवस्थान यदा तु तदेव वृत्तिपञ्चकं सिद्धिसम्पन्नं धर्मिणं सविकल्पं जीवं गोचरयति सदा सिद्धनामकं संपद्यते। तो वृत्तिपञ्चकं सिद्धिसम्पन्नम् अत्र सिद्धे नाम एतेषां धर्मिणि धर्मवृत्तिकृत सिद्धनामकं धर्मिणि तत्र सिद्धनाम धर्मः यदानीं भवति सिद्धः तदानीं सिद्धिनामकं सिद्धनामकं जीवं सविकल्पं धर्मिणं यदानीं जीवं गोचरयति तदा सिद्धनामकं संपद्यते। यदा तु तस्यैव सिद्धस्य धर्मिणो धर्मभूताः सिद्धिर्गोचरयति तदा शक्तिनाम लभ्यते। आसामेव पंचवृत्तीनां सिद्धिसम्पन्नं यदानीं सविकल्पं जीवं गोचरयति वृत्तिपञ्चकं तदानीं तस्य नाम सिद्ध इति नाम भवति। यदा तस्यैव सिद्धस्य धर्मिणो धर्मभूताः सिद्धि गोचरयति तदा शक्ति सिद्धशक्तिमेलापकं तत्र भवति। शक्ति क्वचित् शक्ति इति पदेन योगिनीनां विग्रहणं भवति। ये चर्या पंचकोदये किं भवति सिद्ध शक्ति मेलापकं क्वचित् शक्ति इति पदं योगिनीनां विपर्यायत्वेन स्वीक्रियते। धर्मभूता धर्मिणो धर्मभूता सिद्धिर्गोचरयति तदा शक्तिनाम लभते। सिद्धयो हि तस्सिद्धस्य शक्तयः इति आगमसम्मतम् अर्थं विवरणन्वन् पंचवृत्तितनुं शक्तिरूपा अम्बाम् अज्ञातनामरूप महिम प्रकाशनेन स्तौति। स्पष्टं जातं सिद्धयः सिद्धीनां गोचरत्वं पंचवृत्तीनां पंचमहाभूतात्मकत्वं तत्तेषां गुणानां प्रकाशकत्वं और तत्र सर्वान्ते सिद्धयो हि सिद्धस्य शक्तयः धर्मिणः धर्मभूता सिद्धिर्गोचरयति तदानीं शक्तिः अस्य जीवं सविकल्पं सविकल्पः जीवः सिद्धः सिद्धनाम कथं भवति सविकल्पः जीवस्य धर्मभूताः सिद्धयः यदानीं गोचरयति तदानीं शक्तिः नाम कथं भवति। तो एतावता ये श्लोक सम्बन्धः मीमांसितो। युक्तितोऽम्ब तव वृत्तिपञ्चकम् युक्तितोऽम्ब तव वृत्तिपञ्चकम् पञ्चभूतगुणवृत्तिलक्ष्यते पञ्चभूतगुणवृत्तिलक्ष्यते धर्मवृत्तिकृतसिद्धनामकम् धर्मवृत्तिकृतसिद्धनामकम् धर्मवृत्तिकृतशक्तिनामते धर्मवृत्तिकृतशक्तिनामते। तो एवं युक्ति ही नाम भवति योग चित्तवृत्ति निरोधः। तो योगेन किं भवति युक्तितोऽम्ब तव वृत्तिपञ्चकं पंचभूतगुणवृत्ति लक्ष्यते। वृत्तिपञ्चकम् अर्थात पंचभूतानां प्रमाण विकल्प विपर्यय निद्रा स्मृतयः पंचवृत्तयः पंचभूतगुणवृत्तयः लक्ष्यन्ते। वृत्तिपञ्चकेन भूतपञ्चकं लक्ष्यते प्रकाश्यते प्रतीयते। एषु सत्सु अपि वृत्तिषु सत्सु एव पंचमहाभूतानां भूतपञ्चकं प्रतीयते प्रतीतिर्भवति।
पंचवृत्ति निरोध रूपेण योगेन वृत्तिपंचकम आद्यादित्वात् आद्य आद्य आदित्वात् सर्वविभक्तितः आद्यादित्य सर्वविभक्तितः तसि ये तसिल प्रत्यय अत्र वर्तते तसिल प्रत्ययः पंचभूत गुणवृत्ति पंचकानां पंचानां भूतानां गुणभूता अंगभूता वृत्तिर्व्यापारो यस्य तत्तथा प्रतीयते किंच तदेव वृत्तिपंचकं ते तव धर्मवृत्तिकृत सिद्धनामकं सिद्धनामकं धर्मी सविकल्पः जीवः सिद्धनामकः सिद्धः भवति तस्मिन् धर्मिणि सिद्धि संपन्ने जीवे तत्र सिद्धयः अत्र ये अणिमादि सिद्धीनाम् अत्र प्रसंगः नास्ति तो सिद्धि संपन्ने अर्थात यह ये सकृदपि यह वृत्ति निरोधेन दृष्ट स्वरूपं प्राप्तः पुनः सारूप्यं वृत्ति सारूप्यं प्राप्तः आत्मनः दृष्टा स्वरूपं अविस्मारयन् यह वृत्ति सारूप्यं प्राप्तः स भवति सविकल्पः जीवः सिद्धिनामधेयः सिद्धनामधेयः स जीवः भवति सविकल्पः जीवः जीवे या वृत्तिपंचकस्य वृत्तिर्व्यापारः तस्याकृतं स्वस्य नाम सिद्ध इति येन कर्तृभूतेन वृत्तिपंचकेन तत्तथा भूतम् सिद्ध सविकल्पस्य जीवस्य विधानं सिद्ध सिद्धः इति सिद्धः सिद्धं वा सिद्धम् इति न सिद्धं ये किं वदते कदा निष्ठायां सिद्धं भवति सिद्धं सिद्धं तस्य जीवस्य नाम सिद्धम् और आख्याते नामसु सिद्धः सिद्धनाम सिद्धे सिद्ध इति येन कर्तृभूतेन वृत्तिपंचकेन तत्तथा भूतम् सैव किंच धर्मवृत्तिकृत शक्ति नाम यदानीं धर्म तदानीं यदानीं धर्मिणी सिद्ध संपन्नः जीवः धर्मी वृत्तिकृतः तदानीं सिद्धः यदानीं धर्मवृत्तिकृत धर्मिणी यदानीं अवस्थितः तदानीं सिद्धः और धर्मवृत्ति यदानीं क्रियते अनेन सिद्धेन तदानीं भवति शक्तिः धर्मे सिद्धौ या वृत्तिपंचकस्य वृत्तिः समवभासन रूपो व्यापारः तया कृतं स्वस्य शक्तिनाम तेन कर्तरीभूतेन तत्तादृशं च ते वृत्तिपंचकरूपं वपुर्लक्ष्यता इति पराशक्तिरेव ब्रह्मा विष्णुरुद्र ईश्वर सदाशिव इति पंचसिद्ध पंचकरूपेण अवस्थिता ये पंचक ये पंचकाः सिद्ध इति पदेन ब्रह्मपंचकम् पृथ्वीपतिः ये ब्रह्मा पृथिव्याः अपां किं वर्तते एक ये मानसपूजायां श्लोकः वर्तते सिद्धपंचकरूपेण अवस्थिता इदमेव सिद्धपंचकम् आगमेषु ब्रह्मपंचकपदेन अपि उच्यते ब्रह्मपंचकमेव किं भवति पंचप्रेतासनासीना पंचब्रह्मस्वरूपिणी चिन्मयी परमानंदा विज्ञानघनरूपिणी इति पद्य व्याख्यानावसरे सौभाग्यभास्कर व्याख्यायाम् उक्तं ब्रह्मादि सदाशिवान्तानां पंचानामपि ब्रह्मकूटौ अन्तर्भावात् पंचब्रह्माणां स्वरूपत्वम् अस्याः तो महात्रैपुर त्रिपुरा सिद्धांते भी त्रिदेवानां श्रूयतां ये ईश्वर प्रतिविज्ञा टीकायां माहेश्वराभिनव गुप्तमते त्रयाणां ब्रह्मा विष्णुरुद्राणां शुद्ध विद्यायाम् अंतर्भावः स्वीक्रियते किन्तु तत्र स्वतः अस्माकं मतम् इति न स्पष्टीकृतं केचित् इति केचित्तु अर्थात् मतान्तरेषु तद्भवति त्रिपुरा सिद्धान्तादिषु निर्विशेषमपि ब्रह्म स्वस्मिन् मायाविलासतः ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः इत्याख्यावशतः पंचब्रह्मरूपेण संस्थितम् किंच ब्रह्मपंचकस्य भारती प्रभृतिशक्तिपंचकम् अपि पराशक्तेरेव विकसितं रूपम् यदस्माभिः ये ध्यानश्लोके पठ्यते गणेशपटुकस्तुता रतिसहाय कामान्विता स्मरारिवरविष्टरा स्मरारि ही पंचधा पंचप्रेतासनं पंच तत्र भगवत्याः मंचरूपेण गतास्ते मंचत्वं
द्रुहिण हरिरुद्र प्रवृतयः ते तयैव निर्विशेषम् ब्रह्म स्वस्मिन् मायाविलासतः ब्रह्मा विष्णुश्चतुर्श्च ईश्वरश्च सदाशिव। ये प्रायशः इत्याख्यावशतः पंचब्रह्मरूपेण स्थितः। तत्र पंचब्रह्मणाम् एतेषां व्युत्पत्तिः क्वचित् आगमान्तरे तंत्रांतरे भगवत्या ललाटात् नेत्राभ्याम और वक्षस्थलात् नाभिस्थलात् वा पंचानां व्युत्पत्तिर्भवति। युगपत् तत्र सुप्तप्रबुद्धन्यायेन यथा एकः पंचबालकान् माता एकेनैव प्रस्तरणेन आच्छादयति तथा और तत्प्रस्तरणम् प्रस्तरणम् अपसार्य यथा पंचबालाः युगपदेव समुपपद्यन्ते एवमेव भगवत्याः ललाट नेत्रद्वय हृदय नाभिस्थानेभ्यः पंचानाम् उत्पत्तिर्भवति। अन्यत्र तु पंचकृत्यः परमेश्वर इति कृत्वा पंचकृत्य संपादनाय एक एव निर्विशेष परब्रह्म पंचाकृतिं प्राप्तः। जगत्सूते धाता हरिरवति रुद्रः क्षपयते तिरस्कुर्वन्नेतत् स्वमिव पुरीश स्थिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवं तवाज्ञामालम्ब्य क्षणचलितयोर्भ्रूलतिकयोः। भगवत्या आज्ञापिता पंच ब्रह्माणः स्वस्वव्यापारेषु पंचकृत्येषु प्रवर्तन्ते। अतएव पंचकृत्य संपादनाय एव ब्रह्मणः निर्विशेषस्य ब्रह्मणः स्वस्मिन् मायाविलासतः यद्वा स्वतः ब्रह्म तत्र स्वातंत्र्य शक्तिः भवति स्वतंत्रा चिति स्वतंत्रा विश्वसिद्धि हेतु सा भवति स्वातंत्र्य शक्तिः। स्वातंत्र्य शक्तिः एव तत्तत् ज्ञानेच्छा क्रियाचित परा इति रूपेण स्वात्मानं विभज्य और ब्रह्मा विष्णु रुद्र ईश्वर सदाशिवानां शक्ति रूपेण आविर्भवति। किंच ब्रह्मपंचकस्य भारती वृत्तिशक्ति पंचकम पराशक्तिरेव विकसितं रूपम्। ब्रह्मणो भारती शक्तिः अर्थात् सर्वज्ञकल्पा, विश्वोर्विश्वम्भरा शक्तिः भवति नित्य तृप्तिः और रुद्रस्य रौद्री भवति अनादिबोधात्मिका, ईश्वरस्य ईश्वरी स्वातंत्र्यात्मिका, सदाशिवस्य सदाशिवा नित्यमलुप्त दृक्शक्तिधाम रूपिणी शक्ति सदाशिवस्य। तदुक्तं योगिनी हृदये भावार्थ स्वरूप निरूपण प्रकरणे सप्तदश श्लोक व्याख्यावसमृतानंद योगी कृत दीपाख्य टीकाया ब्रह्मात्र सृष्टावधिपतिरेतस्य भारती शक्तिः तत्र एव अग्रे अनुपदं सृष्टिस्थितौ विष्णु कर्ता विश्वम्भरा अस्य शक्ति स्यात् ततो अग्रे रुद्रोधिपति शक्तिरौद्री स्यात् तत्र सृष्टि संहारे इति ललिता सहस्रनाम्नी तृतीय शतके चतुर्थ्यां कलायां। ये ललिता सहस्रनाम केन पठ्यते? बॉबी भट्ट। जी स्वामी चरण। तत्र शतकानां विभागः त्वया ज्ञायते? जी शतकानां विभागात् न ज्ञायते स्वामी चरण। अस्य संग्रह श्लोकः वर्तते। श्रीमणिसद्धीन् विविध गुडुदरान् विविध गुडुदरो देश नाद पुष्टिभ्यां नामसु शतकारंभः न स्तोभं न पुनरुक्ति शब्दानाम्। श्रीमणिसद्धीं विविध मणि तो विविधानेक विविध इति पदेन ये तृतीय शतकम् आरभ्यते। तस्य चतुर्थ्यां कलायां संहरणीय रुद्ररूपा तिरोधानकरीश्वरी सदाशिवानुग्रहदा पंचकृत्य सृष्टिकर्ता ब्रह्मरूपा संहारणीय रुद्ररूपा तिरोधानकरीश्वरी सदाशिवानुग्रहदा पंचकृत्य परायण। अतः भगवत्याः पंचकृत्य अनुरोधेन एव स्वातंत्र्य शक्तिः स्वात्मानं पंचधा विभज्य तत्र परमेश्वरस्य पंचकृत्य संपादयित्री भवति। श्रवणम्? जी स्वामी चरण। अत्र ईश्वरस्य शक्तिरीश्वरी सदाशिवस्य शक्तिः सदाशिवकण्ठोक्तम् एव। सदाशिवस्य शक्तिः सदाशिवी तत्र अनुग्रह सदाशिवस्य शक्तिः भवति नित्यमलुप्त दृक्शक्ति। अत्र किमपि टीका कारेण कण्ठोक्तमेव तत्र कण्ठीरवेण एव मुक्तं सदाशिव यस्य देवस्य या शक्ति यथा भूषणवाहना इति न्यायेन
सदाशिवस्य सदाशिवी एव शक्तिः, रुद्रस्य रौद्री इति एवं सुकरतया अवगम्यते। किंच उन्मन्यवस्थायामपि उन्मन्यवस्थापि पराशक्तेः परमं रूपं गुरुवक्त्राख्यम्। इदानीं तत्र वरिवस्यारहस्ये अन्विष्यताम्। वरिवस्यारहस्ये समनी भवति शिष्यकरणं। तत्र यद्यपि न लिखितं तदापि करणपरम्पराया श्रूयते। गुरुवक्त्रं भवति उन्मनी अवस्था, शिष्यकरणं भवति समनी अवस्था। यथा गुरुः इदानीं लौकिकदीक्षायाम् उपनयनादिसंस्कारावसरे पेशीछन्नेन गुरोः वक्त्रम् आच्छाद्य शिष्यस्य करणम् आच्छाद्य मन्त्रं करणे फूत्क्रियते, तद्वदत्र आगमशास्त्रे न भवति। आगमशास्त्रे गुरोः साक्षात् अविनाभाव गुरुः साक्षात् शिवः एव, स च शिवः उन्मन्यवस्थायाः परतरः तस्य स्थानं वर्तते। अत एव तद्वक्त्रं गुरुवक्त्रम् उन्मन्यवस्थापि पराशक्तेः परमं रूपं स्वच्छन्दतन्त्रे विलिखितम्। वस्तुतः ये वरिवस्यारहस्यकारेण भास्कररायेन अस्मिन् वरिवस्यारहस्ये यद्वा नित्याषोडशीकारणवे शिष्यवक्त्रं गुरुवक्त्रं भवति उन्मनी अवस्था। यत् अकिञ्चित् चिन्तकस्यैव गुरुणा प्रतिबोधितः तत्सर्वम् उन्मनी अवस्थायां भवति। सुनिर्वाणं परम शुद्धं गुरुवक्त्रं तदुच्यते। सुनिर्वाणं परम शुद्धं, निर्वाणं भवति द्वादशात् अपि उपरि। निर्वाणं यत् भवति द्वादशान्त छेदनिका दीक्षायां, निर्वाण दीक्षायां द्वादशान्तात् उपरि भैरवबिले भवति गुरुवक्त्रम्। अस्याम् अवस्थायां मननं न क्रमते, अतएव उन्मनी। तत्र मनसः तत्र व्यापारः न तत्र वाक् गच्छते, न मनो न विद्मो न विजानीमो। यद् वागेव न गच्छति वचो भी तत् किं निरूपणीयम्। अतएव वाङ् मनसातीता अवस्था भवति समनी। मनसातीता मन अंतःकरण असंभिन्न बोधात्मिका अवस्था भवति उन्मनी अवस्था। उन्मनी अवस्थायाम् एव गुरुवक्त्रम्। ये साधारणतया जने सर्वेभ्यः अस्य पठ्यते गुरोस्तु मौनं व्याख्यानं शिष्यास्तु छिन्न संशयः, किन्तु अस्य पारमार्थिकं रहस्यं कैश्चित् एव ज्ञातुं शक्यते। अत एव उक्तं स्वच्छन्द्रतन्त्रे तत्रैव न च कालः कलाश्चारो न तत्त्वं न च वेदना। उन्मनी अवस्थायां प्रविश्य योगी कालं वञ्चयति। अस्याम् अवस्थायां न कालः कलाश्चत्वार, कालः और कलाः अपि तत्र न भवन्ति, तत्र तत्त्वम् अपि न भवति। तत्त्वोत्तीर्ण अवस्थायां न च देवता, तत्र देवतायाः अपि कस्यचित् अवस्थायां कश्चित् देवता विशेषः भवति। स्वच्छन्दतन्त्रेपि एवमेव उक्तं, किन्तु वरिवस्य तत्र नित्याषोडशीकारणवे शाम्भव दीक्षा प्रकरणे गुरुवक्त्रं भवति उन्मनी इति तत्र स्पष्टीकृतम्। अस्य चैकादशकस्य पराशक्तिस्वरूपस्य स्मरणेन परासिद्धिः समवाप्यत इति दर्शयन् मातृस्वरूपं माहात्म्य प्रकाशनमुखेन मातरं स्तौति। एकादशकस्य पराशक्तेः एकादश रूपाणां एका पराशक्तिरूपस्य स्मरण, पराशक्तिं माहत्य द्वादश, पराशक्तिं विहाय पराशक्तेः एकादश अवराणि रूपाणि एकादशकस्य स्मरणेन परासिद्धिः स्वप्रकाशात्म शिवरूपेण स्थितिरेव परासिद्धिः समवाप्यत इति दर्शयन् मातरं स्तौति। ब्रह्मण प्रभृति सिद्धिपञ्चकम्। क्या बात है, उन्मनी दशां प्राप्तः किम्? नैव सन्टेन पठ्यताम्। ब्रह्मणः प्रवृत्तिसिद्धपञ्चकम्। ब्रह्मणः प्रभृतिसिद्धपञ्चकम्। भारती प्रवृत्तिशक्तिपञ्चकम्। भारती प्रभृतिशक्तिपञ्चकम्। उन्मनीं स्मरति यस्तवाकृतिम्। उन्मनि स्मरति यस्तवाकृतिम्। सिद्धवर्तमनि जयत्यसौ जनः। सिद्धवर्त्मनि जयत्यसौ जनः।
यदि सिद्ध इति पदं स्पष्टं नास्ति, सिद्धपञ्चकं नास्ति, तत्र सिद्धपदं पुरा सविकल्पः जीवः सिद्धः भवति, शक्तिपञ्चकं शक्तिः धर्मिणी भवति, सिद्धः सिद्धः और धर्मे भवति शक्तिपञ्चकम्। उन्मनी अवस्थापि प्राक्तने श्लोके व्याख्याता। एवं या तवाकृतिः, तत्र आकृतिः, जातिः, व्यक्तिः, आकृतिः इत्यादीनां यद्यपि तत्र प्रवेशः प्रसङ्गः नास्ति, तथापि तवाकृतिः इति किमपि भगवत्याः निरूपणाय किमपि अपेक्षते। सिद्धवर्तमनि जयति असौ जनः सिद्धवर्तमनि सिद्धानां सिद्धपञ्चकस्य वर्तमनि मार्गे स्थितः असौ जनः सिद्धः सर्वप्राकृतसंसारधर्मातीतो जयति उत्कृष्टेन वर्तते इति पदयोजना अस्य श्वः अस्य व्याख्यानं भविष्यति। ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने परमात्मने प्रणम्यन्ते नमः शिवाय सततं पंचकृत्य विधायिने इदानन्द घनस्वात्मा परमात्मा नारायण।